ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अभिनवा पाठावल्यां द्वादशः पाठः। द्वादशः अकारान्तः पुल्लिङ्गः द्वादशशब्दः प्रथमा विभक्तिः एकवचनं। पाठः अकारान्तः पुल्लिङ्गः पाठशब्दः प्रथमा विभक्तिः एकवचनं। द्वादशः विशेषणं पाठः विशेष्यः। द्वौ च दश च द्वादश द्वादशानां पूरणः द्वादशः। 12वां पाठ धेनुः। धेनुः उकारान्तः स्त्रीलिङ्गः धेनुशब्दः प्रथमा विभक्तिः एकवचनं। धयति लेढि सुतान् धीयते वत्सैरिति धेनुः। गाय एषा धेनुः एषा सर्वनाम स्त्रीलिङ्ग एतत् शब्दः प्रथमा विभक्तिः एकवचनं। धेनुः उकारान्तः स्त्रीलिङ्गः धेनुशब्दः प्रथमा विभक्तिः एकवचनं। एषा विशेषणं धेनुः विशेष्यः। यः गाय अस्याः चत्वारः पादाः द्वे शृङ्गे एकं लाङ्गूलं च अस्ति। अस्याः सर्वनाम स्त्रीलिङ्ग इदं शब्दः षष्ठी विभक्तिः एकवचनं। चत्वारः संख्यावाची चतुर्शब्दः प्रथमा विभक्तिः बहुवचनं। पादाः अकारान्तः पुल्लिङ्गः पादशब्दः प्रथमा विभक्तिः बहुवचनं। द्वे संख्यावाची द्विशब्दः प्रथमा विभक्तिः द्विवचनं। शृङ्गे अकारान्तः नपुंसकलिङ्ग शृङ्गशब्दः प्रथमा विभक्तिः द्विवचनं। एकं संख्यावाची एकशब्दः प्रथमा विभक्तिः एकवचनं। लाङ्गूलम् अकारान्तः नपुंसकलिङ्ग लाङ्गूलशब्दः प्रथमा विभक्तिः एकवचनं। च अव्ययः अस्ति असभुवि धातुः लट्लकार प्रथमपुरुषः एकवचनं। चत्वारः विशेषणं पादाः विशेष्यः। द्वे विशेषणं शृङ्गे विशेष्यः। एकं विशेषणं लाङ्गूलं विशेष्यः। इसके 4 पैर 2 सींग और 1 पूंछ है। अस्याः वत्सः अत्र तिष्ठति। अस्याः सर्वनाम स्त्रीलिङ्ग इदं शब्दः षष्ठी विभक्तिः एकवचनं। वत्सः अकारान्तः पुल्लिङ्गः वत्सशब्दः प्रथमा विभक्तिः एकवचनं। अत्र अव्ययः तिष्ठति स्थागतनिवृत्तौ धातुः लट्लकार प्रथमपुरुषः एकवचनं। वदतीति वत्सः इसका बछड़ा यहाँ रहता है। धेनोः वर्णः श्वेतः। धेनोः उकारान्तः स्त्रीलिङ्गः धेनुशब्दः षष्ठी विभक्तिः एकवचनं। वर्णः अकारान्तः पुल्लिङ्गः वर्णशब्दः प्रथमा विभक्तिः एकवचनं। श्वेतः अकारान्तः पुल्लिङ्गः श्वेतशब्दः प्रथमा विभक्तिः एकवचनं। श्वेतः विशेषणं वर्णः विशेष्यः। गाय का रंग सफेद। वत्सस्य वर्णः श्यामः। वत्सस्य अकारान्तः पुल्लिङ्गः वत्सशब्दः षष्ठी विभक्तिः एकवचनं। वर्णः अकारान्तः पुल्लिङ्गः वर्णशब्दः प्रथमा विभक्तिः एकवचनं। श्यामः अकारान्तः पुल्लिङ्गः श्यामशब्दः प्रथमा विभक्तिः एकवचनं। श्यामः विशेषणं वर्णः विशेष्यः। बछड़े का रंग काला। वत्सस्य अपि 4 पादाः 2 शृङ्गे एकं लाङ्गूलं च वर्तते। वत्सस्य अकारान्तः पुल्लिङ्गः वत्सशब्दः षष्ठी विभक्तिः एकवचनम्। अपि अव्ययः 4 अकारान्तः संख्यावाची चतुर्शब्दः प्रथमा विभक्तिः बहुवचनं। पादाः अकारान्तः पुल्लिङ्गः पादशब्दः प्रथमा विभक्तिः बहुवचनं। द्वे संख्यावाची द्विशब्दः प्रथमा विभक्तिः द्विवचनं। शृङ्गे अकारान्तः नपुंसकलिङ्ग शृङ्गशब्दः प्रथमा विभक्तिः द्विवचनं। एकं संख्यावाची एकशब्दः प्रथमा विभक्तिः एकवचनं। लाङ्गूलम् अकारान्तः नपुंसकलिङ्ग लाङ्गूलशब्दः प्रथमा विभक्तिः एकवचनं। च अव्ययः वर्तते वृतुवर्तने धातुः लट्लकार प्रथमपुरुषः एकवचनं। बछड़े के भी 4 पैर 2 सींग और 1 पूंछ है। अयं प्रथमं पिबति दुग्धं धेनोः स्तनात्। अयं सर्वनाम पुल्लिङ्ग इदं शब्दः प्रथमा विभक्तिः एकवचनं। प्रथमम् अकारान्तः नपुंसकलिङ्ग प्रथमशब्दः प्रथमा विभक्तिः एकवचनं। पिबति पापाने धातुः लट्लकार प्रथमपुरुषः एकवचनं। दुग्धम् अकारान्तः नपुंसकलिङ्ग दुग्धशब्दः
द्वितीया विभक्तिः एकवचनं धेनोः उकारान्तः स्त्रीलिङ्गः धेनुशब्दः षष्ठी विभक्तिः एकवचनं स्तनात् अकारान्तः पुल्लिङ्गः स्तनशब्दः पंचमी विभक्तिः एकवचनं। यह पहले गाय के स्तन से दूध पीता है। अनन्तरं गोपालः धेनुं दुग्धं दोग्धि। अनन्तरम् अव्ययः गोपालः अकारान्तः पुल्लिङ्गः गोपालशब्दः प्रथमा विभक्तिः एकवचनं धेनुम् उकारान्तः स्त्रीलिङ्गः धेनुशब्दः द्वितीया विभक्तिः एकवचनं दुग्धम् अकारान्तः नपुंसकलिङ्गः दुग्धशब्दः द्वितीया विभक्तिः एकवचनं दोग्धि दुह प्रपूरणे धातुः लट्लकार प्रथमपुरुषः एकवचनं। न विद्यते अंतरम यस्य तत् अनंतरम। गां पालयति इति गोपालः। बाद में गोपालक गाय का दूध दूहता है। धेनोः पार्श्वे सः भूमौ उपविशति वामहस्ते च पात्रं धृत्वा दक्षिणहस्तेन तस्मिन् पात्रे दुग्धं दोग्धि। धेनोः उकारान्तः स्त्रीलिङ्गः धेनुशब्दः षष्ठी विभक्तिः एकवचनं पार्श्वे अव्ययः सः सर्वनामपुल्लिङ्गः तत्शब्दः प्रथमा विभक्तिः एकवचनं भूमौ इकारान्तः स्त्रीलिङ्गः भूमिशब्दः सप्तमी विभक्तिः एकवचनम् उपविशति उपपूर्वक विषप्रवेशने धातुः लट्लकार प्रथमपुरुषः एकवचनं वामहस्ते अकारान्तः पुल्लिङ्गः वामहस्तशब्दः सप्तमी विभक्तिः एकवचनं च अव्ययः पात्रम् अकारान्तः नपुंसकलिङ्गः पात्रशब्दः द्वितीया विभक्तिः एकवचनं धृत्वा अव्ययः दक्षिणहस्तेन अकारान्तः पुल्लिङ्गः दक्षिणहस्तशब्दः तृतीया विभक्तिः एकवचनं तस्मिन् सर्वनाम नपुंसकलिङ्ग तत्शब्दः सप्तमी विभक्तिः एकवचनं पात्रे अकारान्तः नपुंसकलिङ्ग पात्रशब्दः सप्तमी विभक्तिः एकवचनं दुग्धम् अकारान्तः नपुंसकलिङ्ग दुग्धशब्दः द्वितीया विभक्तिः एकवचनं दोग्धि दुह प्रपूरणे धातुः लट्लकार प्रथमपुरुषः एकवचनं। वामः हस्तः वामहस्तः तस्मिन् वामहस्ते दक्षिणः हस्तः दक्षिणहस्तः तेन दक्षिणहस्तेन तस्मिन् विशेषणं पात्रे विशेष्यः। वह गाय के पास भूमि पर बैठता है और बाएं हाथ में पात्र को पकड़कर दाएं हाथ से उस पात्र में दूध दूहता है। अन्यत् पात्रं भूमौ वर्तते गोपालस्य समीपे। अन्यत् सर्वनाम नपुंसकलिङ्ग अन्यत् शब्दः प्रथमा विभक्तिः एकवचनं पात्रम् अकारान्तः नपुंसकलिङ्ग पात्रशब्दः प्रथमा विभक्तिः एकवचनं भूमौ इकारान्तः स्त्रीलिङ्गः भूमिशब्दः सप्तमी विभक्तिः एकवचनं वर्तते वृतुवर्तने धातुः लट्लकार प्रथमपुरुषः एकवचनं गोपालस्य अकारान्तः पुल्लिङ्गः गोपालशब्दः षष्ठी विभक्तिः एकवचनं समीपे अकारान्तः नपुंसकलिङ्ग समीपशब्दः सप्तमी विभक्तिः एकवचनम्। अन्यत् विशेषणं पात्रं विशेष्यः। दूसरा पात्र गोपाल के समीप भूमि पर है। अस्मिन् पात्रे सः दुग्धं निक्षिपति। अस्मिन् सर्वनाम नपुंसकलिङ्ग इदं शब्दः सप्तमी विभक्तिः एकवचनं पात्रे अकारान्तः नपुंसकलिङ्ग पात्रशब्दः सप्तमी विभक्तिः एकवचनं सः सर्वनाम पुल्लिङ्ग तत्शब्दः प्रथमा विभक्तिः एकवचनं दुग्धम् अकारान्तः नपुंसकलिङ्ग दुग्धशब्दः द्वितीया विभक्तिः एकवचनं निक्षिपति निपूर्वक्षिप प्रेरणे धातुः लट्लकार प्रथमपुरुषः एकवचनम्। अस्मिन् विशेषणं पात्रे विशेष्यः। वह इस पात्र में दूध डालता है। ततः पुनरेकदा दुग्धं पिबति वत्सः। ततः अव्ययः पुनः अव्ययः एकदा अव्ययः दुग्धम् अकारान्तः नपुंसकलिङ्ग दुग्धशब्दः द्वितीया विभक्तिः एकवचनं पिबति पापाने धातुः लट्लकार प्रथमपुरुषः एकवचनं वत्सः अकारान्तः पुल्लिङ्गः वत्सशब्दः प्रथमा विभक्तिः एकवचनम्। उसके बाद बछड़ा फिर से एक बार दूध पीता है। प्रभातकालः संध्याकालः च द्वौ दोहनस्य कालौ।
प्रभातकालः अकारान्तः पुल्लिङ्गः प्रभातकालशब्दः प्रथमा विभक्तिः एकवचनं। सन्ध्याकालः अकारान्तः पुल्लिङ्गः सन्ध्याकालशब्दः प्रथमा विभक्तिः एकवचनं। च अव्ययः द्वौ संख्यावाची द्विशब्दः प्रथमा विभक्तिः द्विवचनं। दोहनस्य अकारान्तः नपुंसकलिङ्ग दोहनशब्दः षष्ठी विभक्तिः एकवचनं। कालौ अकारान्तः पुल्लिङ्गः कालशब्दः प्रथमा विभक्तिः द्विवचनं। द्वौ विशेषणं कालौ विशेष्यः। प्रभातस्य कालः प्रभातकालः, संध्यायाः कालः संध्याकालः। प्रातःकाल और संध्या सायंकाल दोहने के दो समय। प्रतिदिनं द्विवारं गोपालः धेनुं दोग्धि। प्रतिदिनम् अव्ययः द्विवारम् अव्ययः। गोपालः अकारान्तः पुल्लिङ्गः गोपालशब्दः प्रथमा विभक्तिः एकवचनं। धेनुम् उकारान्तः स्त्रीलिङ्गः धेनुशब्दः द्वितीया विभक्तिः एकवचनं। दोग्धि दुह प्रपूरणे धातुः लट् लकार प्रथमपुरुषः एकवचनं। दिनं दिनं प्रति प्रतिदिनं। प्रतिदिन गोपालक 2 बार गाय का दूध दूहता है। अस्याः पुरतः कुण्डम् अस्ति। अस्याः सर्वनाम स्त्रीलिंग इदं शब्दः षष्ठी विभक्तिः एकवचनं। पुरतः अव्ययः कुण्डम् अकारान्तः नपुंसकलिंग कुण्डशब्दः प्रथमा विभक्तिः एकवचनम्। अस्ति असभुवि धातुः लट् लकार प्रथमपुरुषः एकवचनम्। इसके आगे कुण्ड है। तत्र किंचित खाद्यं स्थापयति गोपालः। तत्र अव्ययः किंचित अव्ययः खाद्यम् अकारान्तः नपुंसकलिंग खाद्यशब्दः द्वितीया विभक्तिः एकवचनं। स्थापयति स्थापि धातुः लट् लकार प्रथमपुरुषः एकवचनं। गोपालः अकारान्तः पुल्लिङ्गः गोपालशब्दः प्रथमा विभक्तिः एकवचनं। वहाँ कुछ खाने के पदार्थ को रखता है। वहाँ गोपालक कुछ खाने के पदार्थ को रखता है। तत् सर्वं धेनुः भक्षयति। तत् सर्वनाम नपुंसकलिंग तत् शब्दः द्वितीया विभक्तिः एकवचनं। सर्वनाम नपुंसकलिंग सर्वशब्दः द्वितीया विभक्तिः एकवचनं। धेनुः उकारान्तः स्त्रीलिंगः धेनुशब्दः प्रथमा विभक्तिः एकवचनं। भक्षयति भक्ष अदने धातुः लट् लकार प्रथमपुरुषः एकवचनं। गाय उस सबको खाती है। ततः इयं वत्साय गोपालाय च वितरति दुग्धं। ततः अव्ययः इयं सर्वनाम स्त्रीलिंग इदं शब्दः प्रथमा विभक्तिः एकवचनं। वत्साय अकारान्तः पुल्लिङ्गः वत्सशब्दः चतुर्थी विभक्तिः एकवचनं। गोपालाय अकारान्तः पुल्लिङ्गः गोपालशब्दः चतुर्थी विभक्तिः एकवचनं। च अव्ययः वितरति विपूर्वक त्रिप्लवनसन्तरणयोः धातुः लट् लकार प्रथमपुरुषः एकवचनं। दुग्धम् अकारान्तः नपुंसकलिंग दुग्धशब्दः द्वितीया विभक्तिः एकवचनं। उसके बाद यह बछड़े के लिए और गोपालक के लिए दूध देती है। प्रभाते अहम धेनोः दुग्धं पिबामि। प्रभाते अकारान्तः पुल्लिङ्गः प्रभातशब्दः सप्तमी विभक्तिः एकवचनं। अहम सर्वनाम अस्मत् शब्दः प्रथमा विभक्तिः एकवचनं। धेनोः उकारान्तः स्त्रीलिङ्गः धेनुशब्दः षष्ठी विभक्तिः एकवचनं। दुग्धम् अकारान्तः नपुंसकलिंग दुग्धशब्दः द्वितीया विभक्तिः एकवचनं। पिबामि पा पाने धातुः लट् लकार उत्तमपुरुषः एकवचनं। मैं प्रातःकाल गाय का दूध पीता हूँ। तद अतीव मधुरं पथ्यं च वर्तते। तत् सर्वनाम नपुंसकलिंग तत् शब्दः प्रथमा विभक्तिः एकवचनं। अतीव अव्ययः मधुरम् अकारान्तः नपुंसकलिंग मधुरशब्दः प्रथमा विभक्तिः एकवचनं। पथ्यम् अकारान्तः नपुंसकलिंग पथ्यशब्दः प्रथमा विभक्तिः एकवचनं। च अव्ययः वर्तते वृतुवर्तने धातुः लट् लकार प्रथमपुरुषः एकवचनं। वह बहुत ही मधुर और हित करने वाला होता है। आम्लेन मिश्रितं दुग्धं दधि भवति। आम्लेन अकारान्तः पुल्लिङ्गः आम्लशब्दः तृतीया विभक्तिः एकवचनं। मिश्रितम् अकारान्तः नपुंसकलिंग मिश्रितशब्दः प्रथमा विभक्तिः एकवचनं। दुग्धम् अकारान्तः नपुंसकलिंग दुग्धशब्दः प्रथमा विभक्तिः एकवचनं। दधि
इकारान्तः नपुंसकलिंग दधि शब्दः प्रथमा विभक्तिः एकवचनं भवति। भूसत्तायां धातुः लट्लकार प्रथमपुरुषः एकवचनं। मिश्रितं विशेषणं दुग्धं विशेष्यः। खटाई से मिलाया हुआ दूध दही होता है। गोपालस्य भार्या दधि मथनाति। गोपालस्य अकारान्तः पुल्लिङ्गः गोपालशब्दः षष्ठी विभक्तिः एकवचनं भार्या आकारान्तः स्त्रीलिङ्गः भार्या शब्दः प्रथमा विभक्तिः एकवचनं दधि इकारान्तः नपुंसकलिङ्ग दधि शब्दः प्रथमा विभक्तिः एकवचनं मथनाति। मन्थविलोडने धातुः लट्लकार प्रथमपुरुषः एकवचनं। गोपाल की भार्या दही मथती है। तदा तत् तक्रम भवति। तदा अव्ययः तत् सर्वनाम नपुंसकलिंग तत् शब्दः प्रथमा विभक्तिः एकवचनं तक्रम अकारान्तः नपुंसकलिंग तक्र शब्दः प्रथमा विभक्तिः एकवचनं भवति। भूसत्तायां धातुः लट्लकार प्रथमपुरुषः एकवचनं। तत् विशेषणं तक्रम विशेष्यः। तब वह मट्ठा होता है। दधि तक्रम च अम्ले स्तः। दधि इकारान्तः नपुंसकलिंग दधि शब्दः प्रथमा विभक्तिः एकवचनं तक्रम अकारान्तः नपुंसकलिंग तक्र शब्दः प्रथमा विभक्तिः एकवचनं च अव्ययः अम्ले अकारान्तः नपुंसकलिंग अम्ल शब्दः प्रथमा विभक्तिः द्विवचनं स्तः। असभुवि धातुः लट्लकार प्रथमपुरुषः एकवचनं। दही और मट्ठा खट्टे होते हैं। तक्रे प्लवते नवनीतम। तक्रे अकारान्तः नपुंसकलिंग तक्र शब्दः सप्तमी विभक्तिः एकवचनं प्लवते प्लुङ्गतौ धातुः लट्लकार प्रथमपुरुषः एकवचनं। नवनीतम अकारान्तः नपुंसकलिंग नवनीत शब्दः प्रथमा विभक्तिः एकवचनं। मट्ठे में मक्खन तैरता है। तप्तं नवनीतं घृतं भवति। तप्तम् अकारान्तः नपुंसकलिंग तप्त शब्दः प्रथमा विभक्तिः एकवचनं। नवनीतम् अकारान्तः नपुंसकलिंग नवनीत शब्दः प्रथमा विभक्तिः एकवचनं। घृतम् अकारान्तः नपुंसकलिंग घृत शब्दः प्रथमा विभक्तिः एकवचनं भवति। भूसत्तायां धातुः लट्लकार प्रथमपुरुषः एकवचनं। तपाया हुआ मक्खन घी होता है। नवनीतं घृतं च स्वादु वर्तते। नवनीतम् अकारान्तः नपुंसकलिंग नवनीत शब्दः प्रथमा विभक्तिः एकवचनं। घृतम् अकारान्तः नपुंसकलिंग नवनीत घृत शब्दः प्रथमा विभक्तिः एकवचनं च अव्ययः स्वादु उकारान्तः नपुंसकलिंग स्वादु शब्दः प्रथमा विभक्तिः एकवचनं वर्तते। वृत्तुवर्तने धातुः लट्लकार प्रथमपुरुषः एकवचनं। मक्खन और घी स्वादिष्ट होते हैं। दधि तक्रम नवनीतम घृतं च चत्वारः दुग्धस्य विकाराः। दधि इकारान्तः नपुंसकलिंग दधि शब्दः प्रथमा विभक्तिः एकवचनं। तक्रम अकारान्तः नपुंसकलिंग तक्र शब्दः प्रथमा विभक्तिः एकवचनं। नवनीतम अकारान्तः नपुंसकलिंग नवनीत शब्दः प्रथमा विभक्तिः एकवचनं। घृतम् अकारान्तः नपुंसकलिंग घृत शब्दः प्रथमा विभक्तिः एकवचनं च अव्ययः चत्वारः संख्यावाची चतुर्शब्दः प्रथमा विभक्तिः बहुवचनं। दुग्धस्य अकारान्तः नपुंसकलिंग दुग्ध शब्दः षष्ठी विभक्तिः एकवचनं। विकाराः अकारान्तः पुल्लिंगः विकार शब्दः प्रथमा विभक्तिः बहुवचनं। दही मट्ठा मक्खन और घी चार दूध के विकार हैं। बालकृष्णाय बहु रोचन्ते दुग्धम दधि नवनीतं च। बालकृष्णाय अकारान्तः पुल्लिंगः बालकृष्ण शब्दः चतुर्थी विभक्तिः एकवचनं बहु अव्ययः रोचन्ते रुचदीप्ता वभिप्रीतौ च धातुः लट्लकार प्रथमपुरुषः बहुवचनं। दुग्धम अकारान्तः नपुंसकलिंग दुग्ध शब्दः प्रथमा विभक्तिः एकवचनं। दधि इकारान्तः नपुंसकलिंग दधि शब्दः प्रथमा विभक्तिः एकवचनं। नवनीतम अकारान्तः नपुंसकलिंग नवनीत शब्दः प्रथमा विभक्तिः एकवचनं च अव्ययः। बालश्चासौ कृष्णश्च बालकृष्णः तस्मै बालकृष्णाय। बालकृष्ण को दूध दही और मक्खन
बहुत अच्छे लगते हैं। इति द्वादशः पाठः।